उक्तवाकः सुवीरः स्वाहा देवा गातुविदो गातुं वित्त्वा गातुमितमनसस्पत इमन्नो देव यज्ञज्ञ स्वाहा वाचि स्वाहा वातेधा स्वाहा देवेभ्यो गातुविद्भ्यो यज्ञाय परमात्मन इदं नमः पूर्णाहुतिमुत्तमान् जुहोते सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोते अथोऽयं वै पूर्णाहुतिः पूर्णाहुतिमुहूर्तः सुमुहूर्तो स्थितिभवन्तो ब्रुवन्तो सुमुहूर्तो अस्तु। ते नमः त्रिस्ते नमः चतुस्ते नमः पञ्चकृत्तस्ते नमः दशकृत्तस्ते नमः शतकृत्तस्ते नमः आसहस्रकृत्तस्ते नमः परिमितकृत्तस्ते नमः। नमस्ते अस्तु मामायगुंसेः नमस्ते गारभत्याय नमस्ते दक्षिणाग्नये नमः आहवनीयाय महावेद्ये नमो नमः। काण्डद्वयोपपाद्याय कर्म ब्रह्मस्वरूपिणे स्वर्गापवर्गदात्रे च यज्ञेशाय नमो नमः। यज्ञेशाच्युत गोविन्द माधवानन्द केशव कृष्ण विष्णु ऋषिकेश तुभ्यं विश्वात्मने नमः।